पराक्रमः रेकॉर्ड करोतु ओके प्रत्यनीकालङ्कारः प्रत्यनीकं बलवतः शत्रोः पक्षे पराक्रमः जैत्रनेत्रानुगौ कर्णौ उत्पलाभ्याम् अधः कृतौ अर्थात अत्र बलवतः बलवतः इत्यस्य अर्थः कः यस्मिन् समीपे बलं वर्तते सः बलवान् भवति तस्य बलवतः अर्थात प्रबलस्य शत्रोः पक्षे साक्षात् प्रतिकर्तुम् अशक्यस्य इति उक्तम् कुतः अतीव बलं तस्मिन् समीपे वर्तते अतः साक्षात् तं जेतुम् अशक्यं भवति अतः अत्यन्तं प्रबलः सः भवति तादृशस्य प्रबलस्य शत्रोः पक्षे पक्षान्तपातिनि मित्रादिसहाये मित्रादिसहाये इति अर्थात् मित्राणाम् अस्माकं यदि सहायः उपलभ्यते तर्हि पराक्रमः यदि क्रियते अस्माभिः तदानीं प्रत्यनीकालङ्कारः इति उच्यते अर्थात् प्रत्यनीकं बलवतः शत्रोः पक्षे पराक्रमः बलवतः शत्रोः पक्षे पक्षे पराक्रमः यदि उपवर्ण्यते यत्र कुत्रापि तत्र प्रत्यनीकालङ्कारः इति उक्तम् जैत्रनेत्रानुगौ कर्णौ उत्पलाभ्याम् अधः कृतौ इति उदाहरणम् अस्य अर्थः कः उत्पलम् इति पुष्पविशेषः इन्दीवरस्य पुष्पस्य नामधेयं भवति उत्पलपुष्पम् एवञ्च उत्पलाभ्याम् अर्थात् इन्दीवराभ्याम् इन्दीवरदलनयन इति उच्यते सर्वत्रापि जैत्रनेत्रानुगौ स्वजेतृ नेत्रानुसारिणौ कर्णौ जैत्रनेत्रानुगौ स्वजेतृ नेत्रानुसारिणौ कर्णौ अधः कृतौ तिरस्कृतौ अधः प्रदेशे कृतौ इत्यत्र उत्पलाभ्यां साक्षात् नेत्रजये सामर्थ्य अभावात् नेत्रानुसरणशीले श्रोत्रे अधः कृते इति शत्रोः पक्षतिरस्कारवर्णनं वर्णनात् प्रत्यनीकम् अधः कृतशब्दे श्लेषेण तिरस्कार अधः प्रदेशकरणयोः अभेदाध्यावसायः इति उच्यते अर्थात् उत्पलः उत्पलं द्वौ तत्र द्वे उत्पले वर्तेते अर्थात् उत्पलपुष्पद्वयं वर्तते उत्पलपुष्पं किं क्रियते अत्यन्तं सुन्दरं भवति उत्पलपुष्पम् अतः उत्पलपुष्पम् एवम् आलोचितं किमिति आलोचितम् अहम् अस्याः सुन्दर्याः नेत्रोपरि नेत्राभ्याम् उपरि अहं जयं प्राप्नुयाम् इति उत्पलद्वयम् एवम् आलोचितम् यतः सर्वत्रापि नेत्राणां विषये उपमानत्वेन उत्पलद्वयस्य उल्लेखः क्रियते अतः उत्पलद्वयम् एवम् आलोचितम् अहं पुनः नेत्राभ्यां नेत्रयोः उपरि द्विवचनं वर्तते अतः नेत्रयोः उपरि अहं कथमपि जयं प्राप्नुयाम् इति उत्पलद्वयम् आलोचितम् जैत्रनेत्रानुगौ स्वजेतृनेत्र अनुसारिणौ कर्णौ अधः कृतौ परन्तु किमभूत् नेत्रस्य उपरि नेत्रयोः उपरि उत्पलद्वयस्य
जयः नैव प्राप्तः। तदानीं किं कृतं? नेत्रस्य विस्तारः कियत् आसीत्? नेत्रस्य विस्तारः नेत्रं पुनः कर्णपर्यन्तम् आसीत्। तस्याः सुन्दर्याः नेत्रं पुनः कर्णपर्यन्तम् आसीत्। अतः नेत्र अनुसारिणौ वर्तन्ते कर्णौ। तादृश कर्णौ अधः कृतौ। कर्णयोः तिरस्कारः, कर्णयोः तिरस्कारम् एतदुत्पलद्वयं कर्णयोः तिरस्कारं कृतवत्। किम् उत्पलद्वयम्? यद्यपि नेत्रयोः तिरस्कारार्थं जयार्थम् उत्पलद्वयस्य प्रयत्नः आरब्धः, परन्तु नेत्रयोरुपरि जयः नैव शक्यः। यतः सः शत्रुः वर्तते, अत्यन्तं पराक्रमयुक्तः प्रबलः वर्तते, तस्योपरि जयः नैव सम्प्राप्तः। अतः किं कृतं? किमपि जेतव्यं भवति मया इति आलोच्य नेत्रद्वयं यावत्पर्यन्तं नेत्रं गतमासीत्, कर्णपर्यन्तं नेत्रं गतमासीत्। अतः कर्णयोः तिरस्कारः उत्पलद्वयं कर्णयोः तिरस्कारं कृतवत्। तदेव उच्यते जैत्रनेत्रानुगौ कर्णौ उत्पलाभ्याम् अधःकृतौ। अतः कर्णयोः तिरस्कारः अधप्रदेशकर्णयोः अभेदाध्यवसायः इति उच्यते। अत्र अधःकरणम् इत्यस्य अर्थः कः? श्लेषार्थः वर्तते। अधःकृतशब्दस्य श्लेषेण तिरस्कारः इति एकः अर्थः, एवञ्च अधःप्रदेशकरणम् इति अपरः अर्थः। अत्र तिरस्कारः कृतः। अधःप्रदेशकरणं ताभ्यां विहितम् इत्यपि वक्तुं शक्यते। अतः अत्र प्रत्यनीकालङ्कारः। बलवतः शत्रोः पक्षे पराक्रमः। शत्रोः विषये पराक्रमः न, शत्रोः पक्षे पराक्रमः। शत्रुः यत्र वर्तते तत्र पराक्रमस्य प्रदर्शनं क्रियते। साक्षात् शत्रोः समीपे पराक्रमस्य प्रदर्शनं कर्तुं न भवति, यतः सः शत्रुः अतीव बलवान् वर्तते इति मत्वा शत्रोः पक्षः अर्थात् शत्रोः सम्बद्धः यः वर्तते पदार्थः, तत्र यदि जयः प्राप्यते, तत्र यदि स्पर्धा क्रियते तर्हि प्रत्यनीकालङ्कारः। अतः उत्पलद्वयस्य कर्णयोः उपरि जयं प्राप्तुम् उत्पलद्वयस्य प्रयत्नः समाचरितः, परन्तु तदशक्यम्। नेत्रद्वयं यद्वर्तते तत् अतीव बलयुक्तम्। अतः शत्रोः बलम् अत्यधिकं वर्तते इति मत्वा नेत्रस्य अनुसरणं, नेत्रं कियत्पर्यन्तं व्याप्तं वर्तते? कर्णपर्यन्तम्। अतः कर्णयोः उपरि उत्पलद्वयस्य जयः उपलब्धः इति उच्यते। अतः अत्र प्रत्यनीकालङ्कारः। तदेव उच्यते वेर् one being too weak to attack a powerful enemy direct shows valor at one belonging to his camp, enemy's camp. The figure is Pratyanikalangkara. The ears attached to the victorious eyes, तदेव उच्यते। कविभिः एवम् उपवर्ण्यते, कुत्रापि कस्यापि नायिकायाः किं नेत्रं तावत्पर्यन्तं विस्तृतं न भवति, कर्णपर्यन्तं विस्तृतं न भवति,
परन्तु कविभिः तथा उपवर्ण्यते। तस्याः सुन्दर्याः नेत्रं कथम् आसीत्? कर्णपर्यन्तं विस्तृतम् आसीत् नेत्रम् इति उच्यते। तत्स्वीकृत्य इदानीं तदुच्यते। Victorious eyes were subdued by the blue lotuses is the example. Since the eyes extend up to the ears, they are said to be the followers of the eyes. So the blue lotuses are placed over the ears, and hence the ears are said to have been adakrita, which means subdued and placed below. अर्थात कर्णयोः उपरि, अर्थात कर्णेषु कर्णयोः यत् सौन्दर्यं वर्तते ततोप्यधिकरूपेण सौन्दर्यम् उत्पलद्वये सौन्दर्यं वर्तते। एवञ्च स्वकीयेन सौन्दर्येण उत्पलद्वयं नेत्रस्य तिरस्कारं कर्तुम् उत्पलद्वयम् असमर्थं सत् कर्णयोः उपरि जयं पुनः प्राप्तवत् इति उच्यते। प्रत्येनिकस्य अपरम् उदाहरणं मम रूपकीर्तिमहरत्पुवि यः तदनुप्रविष्टहृदयेयमिति त्वयि मत्सरादिवनिरस्तदयः सुतरां क्षिणोति खलु मां मदनः। मम रूपकीर्तिम् अहरद्भुवि यः तदनुप्रविष्टहृदया इयम् इति त्वयि मत्सरादिव निरस्तदयः सुतरां क्षिणोति खलु तां मदनः। एवमुच्यते। मदनः नाम मन्मथः। मदनो मन्मथो मारप्रद्युम्नो मीनकेतनः कन्दर्पो दर्पको अनङ्गः कामः पञ्चशरस्परः इति अमरः। अतः मदनः, मन्मथः, कामः, पञ्चशरः, स्मरः। अत्र मदनः आत्मनः रूपख्यातिं हृतवतः सुन्दरपुरुषस्य अन्यः सुन्दरपुरुषः आसीत्। तत्रापि अत्यन्तं सौन्दर्यम् आसीत्। सुन्दरपुरुषेपि अतीव सौन्दर्यम् आसीत्। तद्दृष्ट्वा अयं मदनः चिन्तयति मत्तोपि अधिकरूपेण सौन्दर्यवान् वर्तते अयं पुरुषः। अतः तं प्रति अहं प्रतीकारं करोमि इति मन्मथः आलोचितवान्। परन्तु स तु सुन्दरपुरुषः यः वर्तते सः अतीव बलवान् आसीत्। अतः सौन्दर्यरूपगुणेन तस्य सुन्दरपुरुषस्य तिरस्कारं कर्तुम् अयं मन्मथः मदनः असमर्थः सञ्जातः। तदानीं किं कृतवान्? ओ, एनं पुरुषं जेतुम् अहं न समर्थः अस्मि, भवतु नाम, परन्तु तस्य सुन्दरपुरुषस्य या नायिका वर्तते, या प्रेयसी वर्तते, तां तदुपरि अहं जयं स्वीकरोमि, तदुपरि अहं जयं प्राप्नोमि इति बुद्ध्या सः किं कृतवान्? तदनुरक्तां तरुणीं निर्दयं क्षिणोति। अतएव सः मन्मथः निर्दयं क्षीणतां प्रयच्छति। कस्मै? तस्यै नायिकायै क्षीणतां सः प्रयच्छति। कः? मन्मथः। कुतः क्षीणतां तत्र प्रयच्छति? स्वशत्रोः उपरि क्षीणतां दातुम् असमर्थः सन् शत्रोः पक्षे या नायिका वर्तते तस्यै पुनः क्षीणतां दत्तवान् इति बहु सुन्दररूपेण अत्र वर्णनं क्रियते। अतः अत्र प्रत्यनीकालङ्कारः। एवञ्च शत्रोः विषये यदि
तिरस्कार कर्तुम् इति असामर्थ्यं भवति अथवा तदुपरि जयं स्वीकर्तुं जयं प्राप्तुम् इति असामर्थ्यं भवति तर्हि शत्रोः पक्षे शत्रुसम्बद्धः यः वर्तते पुरुषः अथवा सम्बद्धा या प्रेयसी वर्तते तदुपरि यदि जयः उपलब्धः इति यत्र उपवर्ण्यते तत्र प्रत्यनीक अलङ्कारः इत्युच्यते। अतः किमभूत् यद्यपि किं सञ्जातम् अत्र कश्चन अत्यन्तं मन्मथादपि कश्चन पुरुषः अत्यन्तं सुन्दरः आसीत् तं पुरुषं दृष्ट्वा काचिन्नायिका तदुपरि प्रीत्या तस्याः अलाभेन तस्य अलाभेन अथवा विरहेण तद्विरहेण क्षीणतां गता यद्यपि परन्तु कविः एवं वर्णयति नैमा तस्याः तस्यै कृते क्षीणताम् अयमेव मन्मथः दत्तवान् समीचीनं यतः मन्मथबाधेन किल तस्यै नायिकायै तस्यां नायिकायां क्षीणता आगता अतः एतद् अतीव समीचीनं वर्तते प्रत्यनीक अलङ्कारः। काव्यार्थापत्यलङ्कारः कैमुत्येनार्थसंसिद्धिः काव्यार्थापत्तिरिष्यते। अर्थापत्तिः इति शास्त्रेषु प्रमाणं भवति काव्यार्थापत्तिः इति उच्यते। हरि ओम् no you complete it okay. Wait, sir.